ये आकाशवाणी दिल्ली है। लीजिए सुनिए माननीय प्रधानमंत्री श्री नरेंद्र मोदी के मन की बात का संस्कृत अनुवाद। मम प्रियाः देशवासिनः नमस्कारः। विगतेषु दिनेषु यः विषयः अस्माकं ध्यानम् आकर्षयत् सः अस्ति चित्रव्याघ्रः। चित्रकविषये संवादाय बहवः सन्देशाः आगताः। भवतु नाम उत्तरप्रदेशस्य अरुणकुमार गुप्त महोदयस्य सन्देशः अथवा तेलंगाना प्रान्तस्य एन् रामचन्द्रन् रघुराम महोदयस्य, गुजरातस्य राजन् महोदयस्य भवतु उत दिल्ल्याः सुब्रत महोदयस्य। देशस्य प्रतिकोणं जनाः भारते चित्रकागमने प्रसन्नतां प्रकटितवन्तः। 30,000,000,000 भारतवासिनः प्रसन्नाः सन्ति, गर्वपूरिताः वर्तन्ते। एतदस्ति भारतस्य प्रकृतिप्रेम। एतस्मिन् विषये जनानां कश्चन समान प्रश्नः एषः अस्ति यत् मोदीवर्य चित्रव्याघ्रान् द्रष्टुम् अवसरं कदा प्राप्स्यामः। सखायः किञ्चन कार्यदलं निर्मितमस्ति। एतत् कार्यदलं चित्रव्याघ्राणां निरीक्षणं करिष्यति, अथ च एतद् द्रक्ष्यति यत् अत्रत्ये परिवेशे ते कियन्मात्रं समाविष्टाः सन्ति। एतेन आधारेण एव कतिपयमासानाम् अनन्तरं कश्चन निर्णयः स्वीकरिष्यते। तदनन्तरं च भवन्तः चित्रव्याघ्रान् द्रष्टुं शक्ष्यन्ति। परं तावता अहं भवतः सर्वान् कानिचन कार्याणि यच्छन् अस्मि। एतदर्थं माइगोव इत्यस्य पटले एका स्पर्धा आयोजयिष्यते, यस्यां सहयोगार्थं जनान् प्रति आग्रहं करोमि। चित्रव्याघ्रान् अवलम्ब्य वयं यत् अभियानं चालयन्तः स्मः, अन्ततः तस्य अभियानस्य नाम किं भवेत्? अपि वयम् एतेषां सर्वेषां चित्रव्याघ्राणां नामकरणविषये विचारयितुं शक्नुमः यत् एतेषु प्रत्येकमपि केन नाम्ना आह्वयेम। वस्तुतः एतन्नामकरणं यदि पारम्परिकं स्यात् तर्हि उत्तमम्, यतः स्वसमाजेन संस्कृत्या परम्परया रिक्थेन च सम्बद्धं यत् किञ्चित् भवेत् तत् अस्मान् सहजतया स्वं प्रति आकर्षयति। नैतावदेव भवन्तः एतदपि सूचयन्तु यत् कथं मनुष्यैः पशुभिः सह व्यवहरणीयम्। अस्माकं मौलिककर्तव्येषु अपि रेस्पेक्ट् फॉर एनिमल्स् इत्येतदर्थम् आग्रहः कृतः अस्ति। अहं भवतः सर्वान् प्रार्थयामि यत् भवन्तः अवश्यम् एतस्यां स्पर्धायां सहभागं कुर्वन्तु। कः जानाति, कदाचित् पारितोषिकरूपेण व्याघ्रदर्शनस्य प्रथमम् अवसरं भवान् एव प्राप्नुयात्। मम प्रियाः देशवासिनः, अद्य सेप्टेम्बर् मासस्य 25 दिनाङ्के देशस्य प्रखर मानवतावादी चिन्तकस्य महतः सुपुत्रस्य दीनदयाल उपाध्याय वर्यस्य जन्मदिनम् आमान्यते। कस्यचिदपि देशस्य युवानः यथाक्रमं स्वकीये अभिज्ञाने गौरवे च गर्वम् आवहन्ति, ते स्वीयान् मौलिक विचारान् दर्शनानि च तावन्ति एव आकर्षकाणि अनुभवन्ति। दीनदयाल वर्यस्य विचाराणां सर्वथा उत्कृष्टता एषा आसीत् यत् तेन स्वकीये जीवने विश्वस्य विपरिवर्तमानाः बृहत्याः सर्वाः परिस्थितयः दृष्टाः आसन्। सः विचारधारा विषयकाणां संघर्षाणां साक्षी आसीत्। अतएव सः एकात्म मानव दर्शनस्य अन्त्योदयस्य च कञ्चन विचारं देशस्य पुरतः उपस्थापितवान्, यः पूर्णतया भारतीयः आसीत्। दीनदयाल वर्यस्य एकात्म मानव दर्शनम् एतादृशः विचारः अस्ति, यः विचारधारा नाम्ना उत्पन्नेभ्यः द्वन्द्वेभ्यः दुराग्रहेभ्यः च मुक्तिं ददाति। तेन मानव समभावं पुरस्कृतवत् भारतीय दर्शनं पुनः विश्वस्य समक्षम् उपस्थापितम्। अस्माकं शास्त्रेषु उक्तमस्ति, आत्मवत् सर्वभूतेषु, अर्थात् वयं प्रतिजीवं समानं मन्येमहि, आत्मनः सदृशं व्यवहराम। आधुनिके सामाजिके राजनीतिके परिप्रेक्ष्ये चापि भारतीय दर्शनं कथं विश्वस्य मार्गदर्शनं कर्तुं प्रभवति इत्येतद् अस्मान् अशिक्षत् दीनदयाल वर्यः। एक प्रकारेण स्वतन्त्रतायाः अनन्तरं देशे या हीनभावना आसीत्, ततः स्वातन्त्र्यं प्रदाप्य सः अस्माकीनां स्वीयां बौद्धिक चेतनाम् अजागर्यत। सः वदति स्म, अस्माकं स्वतन्त्रता तदा एव सार्था भवितुम् अर्हति यदा सा अस्माकं संस्कृतेः अभिज्ञानस्य च अभिव्यक्तिं कुर्यात्।
एतद् विचाराधारेण सः देश विकासाय दृष्टिपथं निर्मितवान्। दीनदयाल उपाध्याय वर्यः कथयति स्म यद् देशस्य प्रगतेः मानाङ्कः अन्तिमे स्थितः जनः भवति। स्वतन्त्रतायाः अमृतकाले वयं दीनदयाल वर्यं यावत् ज्ञास्यामः तेन यावत् शिक्षिष्यामः तावत् एव देशम् अग्रे नेतुं प्रेरणां प्राप्स्यामः। मम प्रियाः देशवासिनः, अद्य आरभ्य 3 दिनानन्तरम् अर्थात् सेप्टेम्बर् मासस्य 28 दिनाङ्के अमृत महोत्सवस्य किञ्चन विशिष्टं दिनम् आगम्यमानम् अस्ति। एतस्मिन् दिने वयं भारतमातुः वीरसुपुत्रस्य भगत सिंहस्य जयन्तीम् आचरिष्यामः। भगत सिंह वर्यस्य जयन्त्याः पूर्वमेव तस्मै श्रद्धाञ्जलि स्वरूपः कश्चन महत्वपूर्ण निर्णयः कृतः। एतद्धि निर्धारितं यत् चण्डीगढस्थस्य विमानपत्तनस्य नाम अधुना हुतिङ्गतस्य भगत सिंह वर्यस्य नाम्ना स्थापयिष्यते। चिरप्रतीक्षितं हि एतदासीत्। अहं पञ्जाबं, चण्डीगढं, हरियाणां च समेत्य देशस्य सर्वजनेभ्यः एतस्य निर्णयस्य अनन्ताः शुभकामनाः प्रकटयामि। सखायाः, स्वीयेभ्यः स्वातन्त्र्यवीरेभ्यः प्रेरणां स्वीकुर्याम। तेषाम् आदर्शमार्गम् अनुसरन्तः तदीय स्वप्नानां भारतं रचयेम। एषः हि तान् प्रति अस्माकं श्रद्धाञ्जलिः भवति। हुतात्मनां स्मारकाणि, तदीय नाम्ना स्थानानि अथ च संस्थानानां नामानि अस्मान् कर्तव्याय प्रेरयन्ति। कतिपय दिनानि पूर्वम् एव देशः कर्तव्यपथे नेतृवर्यस्य सुभाष चन्द्र बोसस्य मूर्तिस्थापनेन अपि एतादृशम् एकं प्रयासं कृतवान्। अधुना हुतात्म भगत सिंहस्य नाम्ना चण्डीगढ विमानपत्तनस्य नाम एतस्यां दिशि इतोपि एकः पदक्षेपः अस्ति। अहम् इच्छामि अमृत महोत्सवे यथा वयं स्वातन्त्र्यवीरैः सम्बद्धान् अवसरान् आचरन्तः स्मः तथैव सेप्टेम्बर् मासस्य 28 दिनाङ्के अपि प्रत्येकं युवा कञ्चन नूतनं प्रयासम् अवश्यं कुर्यात्। मम प्रियाः देशवासिनः, भवतां सर्वेषां पार्श्वे सेप्टेम्बर् मासस्य 28 दिनाङ्कम् आमानयितुम् एकम् इतोपि किञ्चन कारणम् अस्ति। अपि जानन्ति किं तत्? अहं तु केवलं शब्दद्वयं कथयिष्यामि, परम् अहं जानामि भवताम् उत्साहः चतुर्गुणितः वर्धिष्यते। एतौ च शब्दौ स्तः सर्जिकल स्ट्राइक इति। वृद्धः ननु उत्साहः? अस्माकं देशे अमृत महोत्सवस्य यद् अभियानं चलदस्ति तत् पूर्ण मनोयोगेन वयम् आचरेम। स्वप्रसन्नताः सर्वैः सह प्रकटयाम। मम प्रियाः देशवासिनः, कथ्यते यत् जीवन संघर्षे तप्त व्यक्तेः समक्षं कापि बाधा न अवतिष्ठते। दैनिक जीवनचर्यायां वयम् एतादृशान् अपि कतिपय सहयोगिनः अपि पश्यामः ये कामपि शारीरिक समस्यां सम्मुखीकुर्वन्तः सन्ति। बहवः एतादृशाः अपि जनाः सन्ति ये खलु श्रोतुम् असमर्था, उक्त्वा वा स्ववार्ताम् उपस्थापयितुम् अशक्ताः। एतादृशेभ्यः सखाभ्यः सर्वथा बलं भवति साइन लैंग्वेज इत्युक्ते सांकेतिक भाषा। परं भारते आबहुः कालात् समस्या आसीत्, यतः सांकेतिक भाषायै केचन स्पष्टाः भावाः निर्धारिताः नासन्, मानकता नासीत्। एताः समस्याः दूरीकर्तुम् एव 15,200 वर्षे भारतीय सांकेतिक भाषानुसंधान प्रशिक्षण केन्द्रस्य स्थापना जाता। मम प्रसन्नता अस्ति यत् संस्थानम् एतत् अधुनावधि 10,000 शब्दानाम् अथ च भावानां मुद्राणां वा शब्दकोशं सज्जीकृतवदस्ति। दिनद्वय पूर्वम् अर्थात् सेप्टेम्बर् मासीये 23 दिने सांकेतिक भाषा दिनावसरे अनेकेषु विद्यालयीय पाठ्यक्रमेषु अपि सांकेतिक भाषा माध्यमम् आरब्धम्। सांकेतिक भाषायाः निश्चित मानकताम् अनुवर्तयितुम् राष्ट्रिय शिक्षा नीतौ अपि अत्यन्तं बलं विहितम्। सांकेतिक भाषायाः यः शब्दकोशः निर्मितः तस्य चलचित्र निर्मिति पुरस्सरमपि तस्य प्रसारः क्रियमाणः अस्ति। यूट्यूब इति संचार माध्यमे अपि अनेके जनाः अनेकानि संस्थानानि भारतीय सांकेतिक भाषायाः स्वकीयाः वाहिन्यः आरब्धवन्तः। अर्थात् 17 वर्षाणां पूर्वं सांकेतिक भाषा विषयकं यद् अभियानं देशे आरब्धम्
अधुना तस्य लाभः लक्ष्य संख्याकेभ्यः मम दिव्यांग भ्रातृभगिनीभ्यः जायमानः अस्ति। हरियाणा निवासिनी पूजा महोदया तु भारतीय सांकेतिक भाषया अत्यन्तं प्रसन्ना अस्ति। पूर्वं सा स्वपुत्रेण सह संवादम् एव न कर्तुं शक्नोति स्म, परम् 18-2000 वर्षे सांकेतिक भाषायाः प्रशिक्षणं प्राप्य मातृपुत्रयोः द्वयोः अपि जीवनं सरलं जातम्। पूजा महोदयायाः पुत्रः अपि सांकेतिक भाषां पठितवान्, अथ च अनन्तरं स्वकीये विद्यालये कथाकथन स्पर्धायां पारितोषिकमपि विजितवान्। एवं प्रकारेण एव टिंकाजी इत्यस्याः 6 वर्षीया पुत्री अस्ति या श्रोतुं न शक्नोति। टिंकाजी महोदया स्वपुत्रीं सांकेतिक भाषा पाठ्यक्रमं पाठितवती, परं सा स्वयं तां सांकेतिक भाषां न जानाति स्म। एतेन कारणेन सा स्वपुत्र्या सह संवादं न कर्तुं शक्नोति स्म। अधुना टिंकाजी वर्या अपि सांकेतिक भाषायाः प्रशिक्षणं स्वीकृतवती। अधुना च उभे अपि मातृपुत्र्यौ परस्परं सम्यक् संवादं कुरुतः। एतेषां प्रयासानाम् अत्यधिकं लाभः केरलस्य मञ्जुवर्यायै अपि अभवत्। मञ्जुवर्या जन्मतः एव श्रोतुम् अशक्ता अस्ति। न एतावदेव, तदीयायाः पित्रोः जीवने अपि एषा एव स्थितिः आसीत्। एतस्याम् अवस्थायां सांकेतिक भाषा पूर्ण परिवाराय संवाद माध्यमरूपा संवृत्ता। अधुना तु मञ्जुवर्या स्वयमपि सांकेतिक भाषाया शिक्षिका भवितुं निर्णीतवती। सखायाः अहम् एतस्मिन् विषये मन की बात कार्यक्रमे एतदर्थम् अपि चर्चां कुर्वन् अस्मि, येन भारतीय सांकेतिक भाषाम् अवलम्ब्य जागरूकता वर्धेत। एतेन वयं स्वीय दिव्यांग मित्राणाम् आधिक्येन सहायतां कर्तुं शक्षामः। भ्रातरः भगिन्यः च कतिपय दिनेभ्यः पूर्वं ब्रेल लिप्यां लिखितं हेमकोशस्य प्रतिम् अहं प्राप्तवान्। हेमकोशः असमिया भाषायाः सर्वतः प्राचीनेषु शब्दकोशेषु अन्यतमः अस्ति। एषः 19 शताब्दे सज्जीकृतः आसीत्। अस्य च सम्पादनं प्रख्यातेन भाषाविदा हेमचन्द्र बरुआवर्येण कृतम्। हेमकोशस्य ब्रेल संस्करणं प्रायः 10,000 पृष्ठात्मकम् अस्ति, अथ च एतत् 15 ततोप्यधिकेषु वा खण्डेषु प्रकाश्यमानं वर्तते। एतस्मिन् लक्षाधिकानां शब्दानाम् अनुवादः करणीयः अस्ति। एनं संवेदनशील प्रयासम् अहम् अत्यन्तं प्रशंसामि। एवं प्रकारकाः प्रत्येकं प्रयासाः दिव्यांग सखानां कौशल सामर्थ्ययोः वर्धने अत्यन्तं सहयोगिनः भवन्ति। अद्य भारतं पैरा इति दिव्यांग क्रीडासु अपि सफलताया ध्वजान् उत्तोलयति। वयं सर्वे अनेकासु स्पर्धासु एतस्य साक्षिणः स्मः। अद्य अनेके जनाः एतादृशाः सन्ति ये दिव्यांगेषु फिटनेस कल्चर इत्युक्ते स्वास्थ्य संस्कारस्य आधारं यावत् प्रसारणे रताः सन्ति। एतेन दिव्यांगानाम् आत्मविश्वासः दृढतरः भवति। मम प्रियाः देशवासिनः, अहं कतिपय दिनेभ्यः पूर्वं सूरत् वास्तव्याः पुत्र्या अन्वी इत्यनया अमिलम्। अन्व्याः अथ च अन्व्याः योगाभ्यासेन सह मम मेलनम् अत्यन्तं संस्मरणयुतम् अवर्तत। तद्विषये अहं मन की बात इत्यस्य सर्वश्रोतॄन् अवश्यं कथयितुम् इच्छामि। सखायाः अन्वी जन्मना एव डाउन सिंड्रोम इत्यनेन रोगेण पीडिता अस्ति, अथ सा बाल्यात् एव हृदय संबद्धेन गभीर रोगेण युद्धरता अस्ति। यदा सा केवलं 3 मासीया आसीत् तदा एव सा ओपन हार्ट सर्जरी इति हृदय शल्यं सम्मुखीकृतवती। सतीषु एतासु सर्व समस्यासु न तु अन्वी न च तदीयाभिभावकौ पराजयम् अङ्गीकृतवन्तौ। अन्व्याः पितृभ्यां डाउन सिंड्रोम इत्यस्य रोगस्य विषये पूर्णसूचनाः एकत्रीकृताः, अथ च निर्णीतं यत् अन्येषु अन्व्याः निर्भरतां कथं न्यूनां करवाव। ताभ्याम् अन्व्याः लघु लघु विषयकं प्रशिक्षणम् आरब्धं यत् कथं जलस्य चषकः उत्थापनीयः, पादत्राणस्य सूत्रे कथं समीकरणीये, वस्त्राणां कुड्मलाः कथं पिहितव्याः इति। कस्य वस्तुनः किं स्थानं, के उत्तमाः आचाराः, एतत् सर्वम् अत्यन्तं धैर्येण अन्वीं शिक्षितुं ताभ्यां यतितम्। पुत्र्या अन्व्या येन प्रकारेण शिक्षणेच्छा शक्ति प्रदर्शिता, स्वीय प्रतिभा प्रदर्शिता, तया तस्याः पितरौ अपि प्रोत्साहनं प्राप्तवन्तौ। ताभ्यां योग शिक्षणाय अन्वी प्रेरिता।
समस्या एतावती गभीरा आसीत् यत् अन्वी स्वपादयोः स्थातुमपि असमर्था आसीत्। एतस्यां परिस्थितौ तस्याः पितृभ्यां योग शिक्षणाय अन्वी प्रेरिता। प्रथमवारं यदा सा योग प्रशिक्षिकायाः समीपं प्राप्ता तदा सापि द्वन्द्वग्रस्ता आसीत् यत् किम् एषा सरला बाला योगाभ्यासं कर्तुं प्रभविष्यति। परं प्रशिक्षिका अपि कदाचित् अनभिज्ञा आसीत् यत् अन्वी कस्य मृत्तत्वस्य निर्मितिः अस्ति। सा स्वीयमात्रा सह योगाभ्यासम् आरब्धवती। अथ अधुना तु सा योगासनेषु निपुणा जाता। अन्वी अद्य समग्र देशस्य स्पर्धासु सहभागितां करोति, विजयपदकानि च समर्जयति। योगेन अन्व्याः कृते नूतनं जीवनं दत्तम्। अन्वी तु योगम् आत्मसात् कृत्वा जीवनम् एव आत्मसात् कृतवती। अन्व्याः पितरौ माम् अवदताम् यत् योगेन अन्व्याः जीवने अद्भुताः परिष्काराः जाताः। साम्प्रतं तस्याः आत्मविश्वासः आश्चर्यास्पदः जातः। योगेन अन्व्याः शारीरिक स्वास्थ्यमपि उत्कृष्टतरं सञ्जातम्। औषधानाम् आवश्यकता चापि न्यूनतरा जायते। अहमिच्छामि यत् देश विदेशानां मन की बात श्रोतारः अन्व्याः कृते योगस्य लाभानां वैज्ञानिकम् अध्ययनं कुर्वन्तु। अन्वी एकं समीचीनं व्यष्टि अध्ययनम् अस्ति इत्यहं मन्ये। येऽपि वैज्ञानिकाः योगस्य शक्तिं परीक्षितुम् इच्छन्ति तैः अग्रे स्थित्य अन्व्याः साफल्यम् अध्येतव्यम्। अखिलं च जगत् योगशक्त्या अभिज्ञातव्यम्। एतादृशं किमपि अनुसन्धानं विश्वे डाउन सिंड्रोम इत्यनेन पीडितानां बालानां कृते प्रभूतं साहाय्यं कर्तुं शक्नोति। अखिल जगता स्वीकृतमस्ति यत् योगाचरणं शारीरिक मानसिक कल्याणार्थम् अतीव प्रभावी वर्तते। विशेषतः मधुमेह रक्तचाप संबद्धासु समस्यासु योगाचरणं बहु सहायकं भवति। योगस्य एतादृशीं शक्तिं स्वीकृत्य संयुक्त राष्ट्र संघेन प्रतिवर्षं जून मासीयः 21तमः दिनाङ्कः अन्ताराष्ट्रिय योग दिवसत्वेन आचरितुं निर्णीतम्। साम्प्रतं संयुक्त राष्ट्र संघेन भारतस्य अन्यमेकम् अभियानम् अनुमोदितम्। भारतीय उच्च रक्तचाप नियंत्रण कल्पः इत्याख्यः प्रयासः 2017 वर्षे आरब्धः। अस्य अंतर्गतं रक्तचाप समस्याभिः पीडितानां लक्षशो जनानां चिकित्सा शासकीय सेवा केन्द्रेषु सम्पाद्यते। एतेन उपक्रमेण यथा अन्ताराष्ट्रिय संघटनानां ध्यानम् आकर्षितं तन्नूनम् अपूर्वमस्ति। एषः प्रयासः अस्माकं सर्वेषां कृते उत्साहवर्धकः अस्ति यत् येषामपि चिकित्सा संवृत्ता तेषु प्रतिशतं 50 प्रायाणां रक्तचापं नियन्त्रितं जातम्। अहम् अस्य उपक्रमस्य कृते कार्यं कुर्वद्भ्यः सर्वेभ्यः जनेभ्यः वर्धापनं व्याहरामि ये स्वीयेन निरन्तर परिश्रमेण एतं सफलं कृतवन्तः। सखायाः मानव जीवनस्य विकास यात्रा सततं जलेन सम्बद्धा वर्तत। समुद्रः भवेत् नदी वा तडागः वा। भारतस्य सौभाग्यमस्ति यत् प्रायः 7,500 किलोमीटर दीर्घया तटरेखया समुद्रेण अस्माकम् अखण्ड सम्बन्धः अवर्तत। एषा तटरेखा अनेकेभ्यः राज्येभ्यः द्वीपेभ्यश्च सञ्चरति। भारतस्य विविध समुदायानां वैविध्यपूर्णा संस्कृतिः अत्र स्फीयमाना दृश्यते। सहैव च एतेषां तटीय क्षेत्राणां पानाशनमपि जनान् प्रभूतम् आकर्षयति। परन्तु एतैः विनोदपूर्णैः वृत्तैः साकम् एकः दुःखद पक्षः अपि अस्ति। अस्माकम् एतानि तटीय क्षेत्राणि पर्यावरण सम्बद्धानाम् अनेकासां समस्यानां सामुख्यं कुर्वन्ति। जलवायु परिवर्तनं सामुद्रिक पारिस्थितिकी व्यवस्थायाः कृते प्रमुखम् आह्वानं वर्तते। अपरपक्षे च अस्माकं समुद्र तटेषु मालिन्यमपि क्षोभकरं वर्तते। एतेषाम् आह्वानानां सम्मुखीकरणार्थम् अनारतं गम्भीर प्रयासानुष्ठानम् अस्माकं दायित्वमस्ति। अत्राहं देशस्य तटीय क्षेत्रेषु स्वच्छ सागरः सुरक्षित सागरः इति तटीय स्वच्छतायाः प्रयास विषये वक्तुम् इच्छामि। जुलाई मासे 5 दिनाङ्के आरब्धम् एतदभियानं सेप्टेम्बर मासस्य 17 दिने सम्पादितम्। अयं दिवसः तटीय स्वच्छता दिवसः अपि अवर्तत। स्वतन्त्रतायाः अमृत महोत्सवे आरब्धम् इदम् अभियानं
पंचसप्ततेः दिवसेभ्यः प्राचलत्। एतस्मिन् जनसामान्यस्य सहभागित्वं दर्शनीयम् अभवत्। एतस्मिन् अवधौ आहत्य सार्ध 2 मासपर्यन्तं स्वच्छतायाः अनेके कार्यक्रमाः सम्पादिताः। गोवा प्रदेशे सुदीर्घा मानव श्रृंखला निर्मिता। काकिनाडा नगरे गणपति विसर्जन समये जनाः कृतकानां दुष्प्रभाव विषये बोधिताः। एनएसएस संस्थायाः प्रायः 5,000 युवजनैः 30 टन मिताधिकं कृतकं संगृहीतम्। ओडिशा राज्ये 3 दिवसेषु 20,000 विद्यालयीय छात्रैः प्रतिज्ञप्तं यत् ते स्वपरिवारस्य परिवेशस्य च जनान् स्वच्छ समुद्रः सुरक्षित समुद्रश्च इत्यस्य कृते प्रेरयिष्यन्ति। अहमस्मिन् अभियाने भागं गृहीतवद्भ्यः सर्वेभ्यः जनेभ्यः वर्धापनं व्याहरामि। यदाहं निर्वाचितप्रतिनिधिभिः विशेषतः नगराणां महापौरैः ग्रामाणां सरपञ्चैः च साकं सम्भाषे तदा तान् अवश्यम् अध्यर्थयामि यत् तैः स्वच्छता सदृशेषु प्रयासेषु स्थानीय समुदायाः संघटनानि च अवश्यं समावेशनीयानि। कार्यं चैतत् नवाचार पद्धत्या सम्पादनीयम्। बेंगलुरु नगरे दलमेकं यूथ फॉर परिवर्तन इत्यस्ति। विगतेभ्यः 8 वर्षेभ्यः एतद् दलं स्वच्छतादि सामुदायिक कार्येषु संलग्नं वर्तते। एतस्य आदर्शवाक्यं सुस्पष्टम् अस्ति, परिवादं त्यजतु प्रयासं करोतु इति। एतेन दलेन अद्य पर्यन्तं नगरे 70,300 मितानां स्थानानां सौन्दर्यीकरणं सम्पादितम्। प्रत्येकं स्थाने यूथ फॉर परिवर्तन अभियानेन 100,000 मिताः नागरिकाः संयोजिताः। प्रति रविवासरम् अयं कार्यक्रमः प्रातः आरभ्य मध्याह्नपर्यन्तं प्रचलति। अस्मिन् कार्ये अवकराः तु अपसार्यन्ते एव। भित्तिषु चित्रणं कृत्वा कलात्मक रेखाचित्राणाम् आलेखनमपि सम्पाद्यते। केषुचित् स्थानेषु प्रसिद्धजनानाम् आरेखाः उत्प्रेरक सन्देशाः चापि द्रष्टुं शक्यन्ते। बेंगलुरु नगरस्य यूथ फॉर परिवर्तन प्रयासानन्तरम् अहं मेरठ नगरस्य कबाड़ से जुगाड़ इत्यभियान विषयेपि विज्ञापयितुम् इच्छामि। एतद् अभियानं पर्यावरण संरक्षणेन सहैव नगरस्य सौन्दर्यीकरणेनापि सम्बद्धम् अस्ति। अस्य अभियानस्य वैशिष्ट्यमस्ति यत् अस्मिन् लौहस्य अवशेषाः, कृतकानाम् अपशिष्टाः, व्यर्थवाहनचक्राणि, भाण्डारपात्राणि इत्यादीनि अपशिष्ट वस्तूनि उपयुज्यन्ते। अल्पव्ययेन सार्वजनिक स्थानानां सौन्दर्यीकरणं कथं सम्पादनीयम् इत्यनेन अभियानेन द्रष्टुं शक्यते। अनेन अभियानेन सम्बद्धानां सर्वेषां जनानाम् अहं हार्दिकम् अभिनन्दनं करोमि। मम प्रियाः देशवासिनः, अस्मिन् समये देशे सर्वत्र उत्सवभावः दृश्यते। श्वः नवरात्रस्य प्रथमः दिवसः अस्ति। अस्मिन् वयं देव्याः प्रथमरूपस्य मातुः शैलपुत्र्याः पूजनं करिष्यामः। इतः परं 9 दिवसीयाः नियम संयमोपवासाः, ततश्च विजयदशम्याः उत्सवः अपि भविष्यति। एकदृशा विचारेण पश्यामः यद् अस्माकं पर्वसु आस्थाध्यात्म सहितः कियान् गहन सन्देशः समाहितः इति। अनुशासनेन संयमेन च सिद्धि प्राप्तिः, तदनन्तरं च विजय पर्व एषः एव जीवने कस्यापि लक्ष्य साधनस्य मार्गः भवति। दशहरा पर्वानन्तरं धनतेरस अपि च दीपावली उत्सवः अपि आगमिष्यति। सखायाः, विगतवर्षेभ्यः अस्माकम् उत्सवैः सह देशस्य नूतनः सङ्कल्पः अपि सम्बद्धः अस्ति। भवन्तः सर्वे जानन्ति, एषः सङ्कल्पः वोकल फॉर लोकल इत्यस्य वर्तते। साम्प्रतं वयम् आत्मनः पर्वाणाम् उत्साहे स्थानीय कर्मकरान्, शिल्पिनः, व्यापारिणः चापि समावेष्टुं शक्नुमः। अक्टोबर मासस्य 2 दिने महात्मा गान्धिनः जयन्त्यवसरे अस्माभिः एतदभियानं तीव्रतरं कर्तुं प्रतिज्ञा करणीया। खादी, हस्तवेम, हस्तशिल्पोत्पादैः सहैव स्थानीयोत्पादानां क्रयः अवश्यं करणीयः। अस्य उत्सवस्य यथार्थानन्दः तदैव अस्ति यदा सर्वे जनाः अस्य उत्सवस्य सहभागिनः भवन्ति। अतः स्थानीयोत्पादनेन सम्बद्धाः जनाः अपि अस्माभिः अत्र समावेशनीयाः। अस्य उत्तमः उपायः अस्ति यद् वयम् उत्सवेषु
यत्किमपि उपहारत्वेन यच्छामः तस्मिन् स्थानीयोत्पादः समावेशितः स्यात्। अस्मिन् समये अभियानमिदम् एतत् कृतेपि विशिष्टं यतो हि वयं स्वातन्त्र्यस्य अमृत महोत्सवे आत्मनिर्भर भारतस्य लक्ष्यमपि साधयामः। यद्धि स्वतन्त्रतायाः सैनिकानां कृते यथार्थः श्रद्धाञ्जलिः भविष्यति। अतएवाहं भवद्भ्यः निवेदयामि यदस्मिन् समये खादी हस्तवेम हस्तशिल्पोत्पादानां क्रयस्य नूतनं कीर्तिमानं स्थापयन्तु। अस्माभिः दृश्यते यद् उत्सवेषु वस्तूनां संस्थापने स्यूतबन्धने च कृतकानां बहुधा उपयोगः भवति। स्वच्छता पर्वसु कृतकस्यूतानां हानिकारकः अपव्ययः अस्माकम् उत्सवानां भावनायाः विरोधी अस्ति। अतः अस्माभिः केवलं स्थानीय स्तरे निर्मितानाम् अकृतकपुटकानाम् उपयोगः करणीयः। अस्माकं परिवेशे जूट इति पट्टशणस्य कार्पासस्य कदलीफलानां बहूनां पारम्परिकपुटकानां प्रयोगः पुनः वर्धमानः अस्ति। अस्माकं दायित्वमस्ति यत् उत्सवानाम् अवसरे एतेषां वर्धनं करणीयम्। स्वच्छतया च साकम् आत्मनः पर्यावरणीय स्वास्थ्यस्य चापि पालनं व्यवहरणीयम्। मम प्रियाः देशवासिनः, अस्माकं शास्त्रेषु उक्तमस्ति परहित सरिस धर्म नहीं भाई इति, अर्थात परसेवा परोपकार सदृशः धर्मः अन्यः न विद्यते। विगतेषु दिनेषु देशे समाज सेवायाः एतादृशायाः एव भावनायाः अन्यः एकः दृष्टान्तः परिलक्षितः। भवद्भिः अपि दृष्टं भवेत् यत् जनाः अग्रे सृत्वा कञ्चित् क्षयरोगिणं स्वीकुर्वन्ति, तस्य पौष्टिकाहारस्य दायित्वं गृह्णन्ति। वस्तुतः एषः क्षयरोग मुक्त भारताभियानस्य अङ्गः अस्ति। जनसहयोगः कर्तव्यबोधश्च अस्य आधारः वर्तते। सम्यक् पोषणेन यथा समयं योग्यौषध सेवनेन च क्षयरोगस्य चिकित्सा संभाव्या अस्ति। मम विश्वासः अस्ति यत् जनसहयोगस्य अनया शक्त्या भारतं 25-द्विसहस्र वर्ष पर्यन्तं निश्चित रूपेण क्षयरोग मुक्तं भविष्यति। सखायाः संघ शासितेभ्यः दादरा नगर हवेली दमन दीव प्रदेशेभ्यः अपि मया एतादृशम् उदाहरणम् अवाप्तं यत् हृदयग्राह्यम् अस्ति। अत्र आदिवासी क्षेत्रवासिन्या जिनु रावतिया इत्यनया लिखितमस्ति यद् अत्र प्रवर्तमाने ग्राम दत्तक कार्यक्रमे चिकित्सा महाविद्यालयस्य छात्रैः 50 मिताः ग्रामाः स्वीकृताः सन्ति। एतेषु जिनु महाभागायाः ग्रामः अपि अन्यतमः वर्तते। एते चिकित्सा छात्राः रोग परिहारार्थं ग्रामीणान् जागरूकान् कुर्वन्ति, रोगे सति साहाय्यम् अपि कुर्वन्ति, सर्वकारस्य योजनानां विषये अपि सूचनां ददति। एतया परोपकार भावनया ग्रामजनानां जीवने नूतन सुखं समायातम्। एतस्य कृते अहं चिकित्सा महाविद्यालयस्य सर्वेभ्यः छात्रेभ्यः वर्धापनं व्याहरामि। सखायाः मन की बात संदर्भे निरन्तरं नूतन विषयेषु चर्चाः भवन्ति। अनेकवारम् अस्य कार्यक्रमस्य माध्यमेन वयं केषाञ्चन पुरातन विषयाणां पुनरीक्षणस्य गभीरावसरम् अपि प्राप्नुमः। विगते मासे मन की बात इत्यस्मिन् अहं स्थूलान्न विषये अपि च 23-द्विसहस्रतम वर्षम् अन्ताराष्ट्रिय यववर्षत्वेन मानितुं चर्चां कृतवान्। विषयेऽस्मिन् जनाः अतीव उत्सुकाः सन्ति। एतादृशानि बहूनि पत्राणि मया प्राप्तानि, येषु जनाः सूचयन्ति यत् कथं तैः कोदो अन्नं स्वीय दैनन्दिन भोजनस्य अंशत्वेन स्थापितम्। अनेकैः जनैः कोदो निर्मितानां पारम्परिक व्यञ्जनानां विषये अपि सूचितमस्ति। एते महत् परिवर्तनस्य संकेताः सन्ति। जनानाम् उत्साहमेनं दृष्ट्वा अहं मन्ये यद्वयं मिलित्वा एकम् ई-पुस्तकं सज्जीकरवाम, यस्मिन् जनाः यवनिर्मितानि व्यञ्जनानि स्वीयानुभवान् च संविभाजयितुं पारयन्तु। एते महत् परिवर्तनस्य संकेताः सन्ति। जनानाम् उत्साहमेनं दृष्ट्वा अहं मन्ये यद्वयं मिलित्वा एकम् ई-पुस्तकं सज्जीकरवाम, यस्मिन् जनाः यवनिर्मितानि व्यञ्जनानि स्वीयानुभवान् च संविभाजयितुं शक्नुयुः। एतेन अन्ताराष्ट्रिय यववर्षस्य आरम्भात् पूर्वमेव अस्मत्सकाशं कोदो विषयकः विश्वकोशः सन्नद्धः भविष्यति। तदा चैषः माई गोव पोर्टल उपरि प्रकाशयितुं शक्यते। सखायाः
मनोगतमित्यस्मिन् एतद्वारम् एतावदेव परं प्रतिष्ठन् अहं भवद्भ्यः राष्ट्रिय क्रीडानां विषयेऽपि वक्तुमिच्छामि। गुजराते सेप्टेम्बर मासे 29तमे दिने राष्ट्रिय खेलानाम् आरम्भः भविष्यति। एषः अतीव विशेषावसरः, यतो हि राष्ट्रिय क्रीडानाम् आयोजनं बहुवर्षेभ्यः परं क्रियते। कोविड महारोग कारणात् प्राक्तनानि आयोजनानि निरस्तीकृतानि आसन्। अस्याः क्रीडा स्पर्धायाः सहभागिभ्यः प्रत्येकं क्रीडकाय मम शुभकामनाः। एतेषु दिनेषु क्रीडकानाम् उत्साहवर्धनार्थम् अहं तेषां मध्ये एव स्थास्यामि। भवन्तः सर्वेपि राष्ट्रिय क्रीडानाम् अन्वीक्षणेन स्वीय क्रीडकान् प्रोत्साहयन्तु। साम्प्रतमहं प्रस्थानं करोमि। आगामिनि मासे मन की बात प्रसारणे पुनः नूतन विषयैः सह पुनः मेलिष्यामः। धन्यवादः, नमस्कारः। अभी आप माननीय प्रधानमंत्री श्री नरेंद्र मोदी के मन की बात का संस्कृत अनुवाद सुन रहे थे। ये कार्यक्रम आकाशवाणी के दिल्ली केंद्र से प्रसारित किया गया।